श्री सूक्तम. ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कां सोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुक्तिपासा मलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वात् निर्णोत् मे गृहात् गन्धद्वारा दुराधर्षा नित्यपुष्टां करिशिनीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टि पिङ्गला पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयात्याच मन्महम् श्रियं पञ्चदर्शं च श्रीकामः सततं जपेत् पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यमल्भ्यामहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभतां देवी सर्वकामाश्च देहि मे पद्मानने पद्मवि पद्मपत्रे पद्मप्रिये पद्मतलायताक्षी विश्वप्रिये विष्णुमनोमुकुले त्वत्पादपद्ममयि सन्निधस्त्व पुत्रं पौत्रं धनं धान्यं हस्तेष्वादिकवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पति वरुणं धनम् अस्तु मे वैनतेयं सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलतारा शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमादेवीं माधवी माधवप्रियां लक्ष्मीं प्रियसखी देवी नमाम्युच्युत वल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वम् आयुष्यम् आरोग्यम् आविधात शोभमानं मह्यते धान्यं धनं पशु बहुपुत्र लाभं शतसंवत्सरं दीर्घमायुः इति श्री सूक्तम्.